ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम्। दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्धप्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वसवः साध्या ह्यश्विनो मरुतो मनुः वायुर्वह्नि प्रजा प्राण ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः। हरिदश्वः सहस्रार्चिः सप्त सप्तिर्मरीचिमान् तिमिरोर्मथनः शम्भुः त्वष्टा मार्ताण्ड अंशुमान्। हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्कः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीधिप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गळः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जयभद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नम उग्राय वीराय सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वह्नये विश्वकर्मणे समस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वै भूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम्। वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः। येनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिं एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि। एवमुक्त्वा तदागस्त्यो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमात् सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। अथ रविरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपति संक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति इति आदित्यहृदयम्। श्री सूर्य सुप्रभातम्। उत्तिष्ठोत्तिष्ठ दिवाकर शरणागतवत्सल सर्वलोकैकनाथस्य सुप्रभातं सुमङ्गलम्। सप्तास्वरथमारूढं प्रभाकर महात्मने प्रातः काले सुराराध्य सुप्रभातं सुमङ्गलम्। भानुमण्डलमध्यस्थ भास्कराय नमोऽस्तु ते सर्वपापविनाशाय सुप्रभातं सुमङ्गलम्। तमोहराय देवाय जगत्प्रकाशकारिणे सूर्यनारायणायैव सुप्रभातं सुमङ्गलम्। किरणैर्विश्वसन्नादं कुर्वन् सर्वसुखप्रदः आदित्याय नमस्तुभ्यं सर्वलोकप्रकाशाय सुप्रभातं सुमङ्गलम्। सप्तलोकप्रदीपाय सप्तरश्मि समन्विते। सर्वदुःखविनाशाय सुप्रभातं सुमङ्गलम्। अरुणोदयसंनादैः पक्षिगीतसमन्वितैः सूर्यदेवाय संनाद सुप्रभातं सुमङ्गलम्। कमलाकरसंस्थाय कमलाक्षप्रियाय च सर्वसम्पत्प्रदात्रे ते सुप्रभातं सुमङ्गलम्। तपनाय तपस्विन्यै तापसान्तरवासिने दीप्तरूपाय देवाय सुप्रभातं सुमङ्गलम्। सर्ववेदस्वरूपाय सर्वज्ञानप्रदाय च सूर्यलोकप्रकाशाय सुप्रभातं सुमङ्गलम्। चन्द्रसूर्याग्निनेत्राय त्रिगुणात्मकरूपिणे सर्वदेवाधिनाथाय सुप्रभातं सुमङ्गलम्। समस्तजगदानन्ददात्रे दीप्तकिरीटिने सूर्यराजाय देवाय सुप्रभातं सुमङ्गलम्। पद्मपत्रविशालाक्ष पद्महस्तसमन्वित सर्वरोगविनाशाय सुप्रभातं सुमङ्गलम्। धर्मसंस्थापनार्थाय धरणीप्रकाशकाय च सूर्यदेवाय सत्याय सुप्रभातं सुमङ्गलम्। मुनिगणैः स्तूयमानाय मुनिहृदयवासिने सर्वलोकैकदीपाय सुप्रभातं सुमङ्गलम्। अग्निहोत्र समुद्भूत दीप्ततेजसमन्विते सूर्यलोकाधिनाथाय सुप्रभातं सुमङ्गलम्। सर्वदैवत संसेव्य सर्वपुण्यफलप्रद आदित्याय महात्मने सुप्रभातं सुमङ्गलम्। रवये रविरूपाय रविलोकप्रदीपक सर्वशत्रुविनाशाय सुप्रभातं सुमङ्गलम्। द्वादशात्मस्वरूपाय द्वादशाक्षरमन्त्रिणे सूर्यमण्डलवासाय सुप्रभातं सुमङ्गलम्। विश्वसाक्षिणे तुभ्यं विश्वरूपाय ते नमः। सर्वकर्मफलदात्रे सुप्रभातं सुमङ्गलम्। सन्ध्यावन्दनसन्तुष्ट सन्ध्यारागविराजिते सूर्यदेवाय शान्ताय सुप्रभातं सुमङ्गलम्। गायत्री मन्त्ररूपाय गायत्रीपतये नमः। सर्वविद्याप्रदात्रे ते सुप्रभातं सुमङ्गलम्। अरुणाय समायुक्तरथस्थाय नमोऽस्तु ते। सर्वसंसारताराय सुप्रभातं सुमङ्गलम्। सवित्रे सवितादीप्त सवितृतेजसे नमः। सर्वलोकैकसंरक्ष सुप्रभातं सुमङ्गलम्। सूर्यपुत्राभिरक्षाय सूर्यवंशप्रवर्धने सर्वाधाराय देवाय सुप्रभातं सुमङ्गलम्। नक्षत्रगणसंनाद चन्द्रमण्डलशोभिते सूर्यदेवाय दीपाय सुप्रभातं सुमङ्गलम्। प्रभातसमये देव प्रभाकर सुरेश्वर सर्वजीवप्रकाशाय सुप्रभातं सुमङ्गलम्। सर्वतीर्थाधिनाथाय सर्वतापविनाशिने सूर्यलोकप्रभावाय सुप्रभातं सुमङ्गलम्। जगदीशाय तुभ्यं च जगत्संरक्षकाय च सूर्यदेवाय सर्वाय सुप्रभातं सुमङ्गलम्। दीप्तसिंहासनासीन दीप्तरश्मि समाकुल सर्वलोकैकनाथाय सुप्रभातं सुमङ्गलम्। पुष्कराम्भोज सम्भूत पुष्कराक्षसमप्रभ सर्वसम्पद्धदाताय सुप्रभातं सुमङ्गलम्। अष्टसिद्धिप्रदाताय अष्टपापविनाशक सूर्यदेवाय धीराय सुप्रभातं सुमङ्गलम्। श्रीसूर्यकवचम्। श्रीभैरव उवाच। यो देवदेवो भगवान् भास्करो महसां निधिः गायत्री नायको भास्वान् सवितेति प्रगीयते। तस्याहं कवचं दिव्यं वज्रपञ्जरकाभिदम् सर्वमन्त्रमयं गुह्यं मूलविद्यारहस्यकम्। सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिबर्हणम्। सर्वशत्रुसमूहज्ञं सङ्ग्रामे विजयप्रदम् सर्वतेजोमयं सर्वदेवदानवपूजितम्। रणे राजभये घोरे सर्वोपद्रवनाशनम् मातृकावेष्टितं वर्म भैरवानननिर्गतम्। ग्रहपीडाहरं देवि सर्वसङ्कटनाशनम्। धारणादस्य देवेशि ब्रह्मालोकपितामहः विष्णुर्नारायणो देवि रणे दैत्यां जिष्यति। शङ्करः सर्वलोकेशो वासवोऽपि दिवस्पतिः ओषधीशस्य श्रीदेवि शिवोऽहं भैरवेश्वरः। मन्त्रात्मकं परं वर्म सवितुः सारमुत्तमम्। यो धारयेद्भुजे मूर्ध्नि रविवारे महेश्वरी स राजवल्लभो लोके तेजस्वी वैरिमर्दनः। बहुनोक्तेन किं देवि कवचस्यास्य धारणात् इह लक्ष्मीधनारोग्यवृद्धिर्भवति नान्यथा। परत्र परमामुक्तिर्देवानामपि दुर्लभा। कवचस्यास्य देवेशि मूलविद्यामयस्य च वज्रपञ्जरकाख्यस्य मुनिर्ब्रह्मा समीरितः। गायत्र्यं छन्द इत्युक्तं देवता सविता स्मृतः। मायाबीजं शरत्शक्तिर्नमः कीलकमेश्वरे। सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः। इति श्रीकवचं दिव्यं वज्रपञ्जरकाभिधम् सर्वदेवरहस्यं च मातृकामन्त्रवेष्टितम्। महारोगभयज्ञं च पापज्ञं मन्मुखोदितम्। गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे। लिखित्वा रविवारे तु तिष्ये वा जन्मभे प्रिये। अष्टगन्धेन दिव्येन सुधाक्षीरेण पार्वती अर्कक्षीरेण पुण्येन भूच्युत्वचि महेश्वरी। कनकी काष्ठलेखन्या कवचं भास्करोदये। श्वेतसूत्रेण रक्तेन श्यामेनावेष्टयेत्कुटीं। सौवर्णेनाथ संवेष्ट्य धारयेन्मूर्ध्नि वा भुजे। रणे रिपूञ्जयेद्देवि वादे सदसि जेष्यते। राजमान्यो भवेन्नित्यं सर्वतेजोमयो भवेत्। कण्ठस्था पुत्रदा देवि कुक्षिस्था रोगनाशिनी। शिरस्था गुटिका देव्या राकलोकवशङ्करे। भुजस्था धनदा नित्यं तेजो बुद्धिविवर्धिनी। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना। कण्ठे साधारयेन्नित्यं बहुपुत्रा प्रजायये। यस्य देहे भवेन्नित्यं गुटिकैषा महेश्वरी। महास्त्राणीन्द्रमुक्तानि ब्रह्मास्त्रादीनि पार्वती। तद्देहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः। त्रिकालं यः पठेन्नित्यं कवचं वज्रपञ्जरम्। तस्य सद्यो महादेवि सविता वरदो भवेत्। अज्ञात्वा कवचं देवि पूजयेद्यस्त्रयेतनुम्। तस्य पूजाचितं पुण्यं जन्मकोटिषु निष्फलम्। शतावत्तं पठेद्वर्म सप्तम्यां रविवासरे। महाकुष्ठादितो देवि मुच्यते नात्र संशयः। निरोगो यः पठेद्वर्म दरिद्रो वज्रपञ्जरम्। लक्ष्मीवान् जयते देवि सद्यः सूर्यप्रसादतः। भक्त्या यः प्रपठेद्देवि कवचं प्रत्यहं प्रिये। इह लोके श्रियं भुक्त्वा देहान्ते मुक्तिमाप्नुयात्। इति श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये वज्रपञ्जराख्यसूर्यकवचनिरूपणं त्रयस्त्रिंशः पटलः। साम्ब उवाच। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्तास्वरथमारूढं प्रचण्डं कश्यपात्मजम्। श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महाशूरं ब्रह्मविष्णुमहेश्वरम्। बृंहितं तेजसां पुञ्जं वायुमाकाशमेव च। प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धोकपुष्पसङ्कासं हारकुण्डलभूषितम्। एकचक्ररथं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठेन्नित्यं ग्रहपीडा प्रणाशनम्। अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आमिषं मधुपानं च यः करोति रविर्दिने। सप्तजन्म भवेद्रोगी जन्म जन्म दरिद्रता। स्त्री। स्त्रीतैलमधुमांसानि ये त्यजन्ति रवेर्दिने न व्याधि शोकदारिद्र्यं सूर्यलोकं स गच्छति। इति श्री सूर्याष्टकम्। श्रीसूर्याष्टोत्तरशतनामावलिः। ॐ सूर्याय नमः। ॐ अर्यम्णे नमः। ॐ भगाय नमः। ॐ त्वष्ट्रे नमः। ॐ पूष्णे नमः। ॐ अर्काय नमः। ॐ सवित्रे नमः। ॐ रवये नमः। ॐ गभस्तिमते नमः। ॐ अजाय नमः। ॐ कालाय नमः। ॐ मृत्यवे नमः। ॐ धात्रे नमः। ॐ प्रभाकराय नमः। ॐ पृथिव्यै नमः। ॐ अपाय नमः। ॐ तेजसे नमः। ॐ खाय नमः। ॐ वायवे नमः। ॐ परायणाय नमः। ॐ सोमाय नमः। ॐ बृहस्पतये नमः। ॐ शुक्राय नमः। ॐ बुधाय नमः। ॐ अङ्गारकाय नमः। ॐ इन्द्राय नमः। ॐ विवस्वते नमः। ॐ दीप्तांशवे नमः। ॐ शुचये नमः। ॐ सौरये नमः। ॐ शनैश्चराय नमः। ॐ ब्रह्मणे नमः। ॐ विष्णवे नमः। ॐ रुद्राय नमः। ॐ स्कन्दाय नमः। ॐ वैश्रवणाय नमः। ॐ यमाय नमः। ॐ वैद्युताय नमः। ॐ जाठराय नमः। ॐ अग्नये नमः। ॐ ऐन्धनाय नमः। ॐ तेजसाम्पतये नमः। ॐ धर्मध्वजाय नमः। ॐ वेदकर्त्रे नमः। ॐ वेदाङ्गाय नमः। ॐ वेदवाहनाय नमः। ॐ कृताय नमः। ॐ त्रेत्रे नमः। ॐ द्वापराय नमः। ॐ कलये नमः। ॐ सर्वामराश्रयाय नमः। ॐ कलाकाष्ठाय नमः। ॐ मुहूर्ताय नमः। ॐ पक्षाय नमः। ॐ मासाय नमः। ॐ ऋतवे नमः। ॐ संवत्सरकराय नमः। ॐ अश्वत्थाय नमः। ॐ कालचक्राय नमः। ॐ विभावसवे नमः। ॐ पुरुषाय नमः। ॐ शाश्वताय नमः। ॐ योगिने नमः। ॐ व्यक्ताव्यक्ताय नमः। ॐ सनातनाय नमः। ॐ लोकाध्यक्षाय नमः। ॐ प्रजाध्यक्षाय नमः। ॐ विश्वकर्मणे नमः। ॐ तमोनुदाय नमः। ॐ वरुणाय नमः। ॐ सागराय नमः। ॐ अंशवे नमः। ॐ जीमूताय नमः। ॐ जीवनाय नमः। ॐ अरिघ्ने नमः। ॐ भूताश्रयाय नमः। ॐ भूतपतये नमः। ॐ सर्वभूतनिषेविताय नमः। ॐ मणये नमः। ॐ सुवर्णाय नमः। ॐ भूतादये नमः। ॐ कामदाय नमः। ॐ सर्वतोमुखाय नमः। ॐ जयाय नमः। ॐ विशालाय नमः। ॐ वरदाय नमः। दाक्षाय नमः। ॐ पित्रे नमः। ॐ मात्रे नमः। ॐ पितामहाय नमः। ॐ स्वर्गद्वाराय नमः। ॐ प्रजाद्वाराय नमः। ॐ मोक्षद्वाराय नमः। ॐ त्रिविष्टपाय नमः। ॐ देहकर्त्रे नमः। ॐ प्रशान्तात्मने नमः। ॐ विश्वात्मने नमः। ॐ विश्वतोमुखाय नमः। ॐ चराचरात्मने नमः। ॐ सूक्ष्मात्मने नमः। ॐ मैत्रेण वपुषान्विताय नमः। इति श्रीमन्महाभारते आरण्यकपर्वणि तृतीयोऽध्याये श्रीसूर्याष्टोत्तरशतनामावली।